परिकल्पिता शिशुभितो वर्त्मा पुनर्जन्मना मात्मेत्यात्मविदां चतुश्च जयतां भरता अमरज्योतिषां लोकानां प्रलयो भवस्थितिभुवो चानेकदाया स्मृतौ वाचं न सददात्मनेकवीर्णा त्रैलोक्यदीपोरवि नमस्ते। इदानीम् अहं प्राणियस्य विभागयो अङ्गविभागयो मेषादि द्वादशराशि कस्य कस्य अङ्गे भवति अस्मिन् विषये अहं वदामि। अस्मिन् विषये वराहमिहिराचार्यः बृहज्जातकग्रन्थे उक्तवान् किर्यां शिरो वक्त्रगलो विशून्ये पादं श्रुतं पृष्ठमुरोधपार्श्वे कुक्षिक्षपानं गृहमेढमुष्टौ स्पृक्षपुच्छात् चतुष्पदानि। वराहमिहिराचार्यः उक्तवान् मस्तके मेषराशि भवति। चतुष्पाद प्राणस्य मस्तके मेषराशि भवति एवं वृषराशि मुखम् एवं कंठे भवति। मुखम् एवं कंठे वृषराशि भवति। मिथुन राशि चरण एवं गन्धः एवं भवति एवं कर्क राशि पृष्ठे भवति वस्ति पृष्ठे भवति एवं सिंह राशि छाती भवति। छाती इत्युक्ते हृदये सिंह राशि भवति एवं कन्या राशि पार्श्वे भवति एवं तुला राशि उदरे तुला राशि भवति एवं गुदमार्गः वृश्चिक राशि भवति एवं पृष्ठे पादा चतुष्पाद प्राणस्य पृष्ठे सपादा भवति तस्य धनुराशि भवति एवं मकर राशि लिंगे मकर राशि भवति एवं कुंभः मांसपिंडे संपूर्ण मांसपिंडे कुंभ राशि भवति एवं पुच्छविभागस्य स्थाने मीन राशि भवति।